श्रीमन्नारायणीयं नाशकं तृणावर्तवधम् त्वामे कदा गुरुमरुत्पुरनाथ वोढुं गाढाधिरूढगरिमाणमपारयन्ति मा माता निधाय शयने किमिदम् वतेति ध्यायन्त्यचेष्टत गृहेषु निविष्टशङ्गा तावद्विदूरमुपकर्णितघोरघोष ता व्याजृम्भिपां सुपडली परिपूरिताशा वात्या वपुः स किल दैत्यवरस्त्रिणावर्ताख्यो जहारजनमानसहारिणन्त्वाम् दामपां सुतिमिराखतदृष्टिपाद द्रष्टुं किमप्यकुशले पशुपाललोके हा बालकस्य किमिति त्वदुपान्दमाप्ता मा माता भवन्तमविलोक्यवृषं रुरोद च भावत् कभारपरिधारणलूनवेग सङ्कोचमाप तदनुक्षतपां सुघोषे घोषे व्यतायत भवज्जननी निनाद रोदोपकर्णनवशादुपगम्यगेगं क्रन्दत् सुनन्दमुखगोपकुलेषु दीनत्वाखिलमुक् मुमुक्षु त्वय्यप्रमुञ्जति पपादव्यदेशादाकुलास्तदनुगोपगणाबिष्ठपाषाणपृष्ठभुविदेहमतिस्थविष्ठम् प्रैक्षन्द हन्त निपतन्दममुष्यवक्षस्य क्षीणमेव च भवन्दमलम् हसन्दम् पातपरिपिष्टगरिष्ठदेहभ्रष्टासु दुष्टदनुजोपरिध्रष्टहासं हाघ्रानमम्बुजकरेण भवन्तमेत्य गोपादधुर्गिरिवरादिव नीलरत्नम् एकैकमाशु परिगृह्य निकामनन्दन्नन्दादिगोपरिरत्नविचुम्बिदाङ्गम् आदातु काम परिशङ्कितगोपनारी हस्ताम्बुजप्रपतितं प्रणुमो भवन्तं भूयोऽपि किं नु कृणुम प्रणतार्तिहारी गोविन्द एव परिपालयताल् सुदन्न इत्यादिमातरपितृप्रमुखै तदानीम् सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकम् दनुजमेव मयि प्रधुन्वन् वातोद्भवान् मम गदान् किमुदाुनोषि किं वा करोमि पुनरप्यनिलाल निःशेषरोगशमनम् उरर्थये त्वाम्